ॐ सं शनैश्चराय नमः। अथ श्री शनिरक्षा महाकवचं विनियोगः। अस्य श्री शनैश्चर कवच स्तोत्रमन्त्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, श्रीं शक्तिः, शूं कीलकं, शनैश्चर प्रीत्यर्थे पाठे विनियोगः। अथ ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितत्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। षडस्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरीदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः, नेत्रे छायात्मजः पातु कर्णो यमानुजां, नासां वैवस्वतः पातु मुखं मे भास्करः सदा, स्कन्दकण्ठश्च मे कण्ठा भुजौ पातु महाभुजा, स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः, वक्षः पातु यमभ्राता कुक्षिं पात्वस्यतस्तथा, नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा, उरु ममान्तकः पातु यमो जानुयुगं तथा, पदौ मन्दगतिः पातु शर्वाङ्ग पातु पिप्पलः, अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः, न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजा। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेयन्निर्मितं पुरा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितत्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। षडस्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरीदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः, नेत्रे छायात्मजः पातु कर्णो यमानुजां, नासां वैवस्वतः पातु मुखं मे भास्करः सदा, स्कन्दकण्ठश्च मे कण्ठा भुजौ पातु महाभुजा, स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः, वक्षः पातु यमभ्राता कुक्षिं पात्वस्यतस्तथा, नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा, उरु ममान्तकः पातु यमो जानुयुगं तथा, पदौ मन्दगतिः पातु शर्वाङ्ग पातु पिप्पलः, अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः, न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजा। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि। सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेयन्निर्मितं पुरा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। नीलाम्बरो नीलिवपुः किरीटी गृध्रस्थितत्रासकरो धनुष्मान् चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। षड्स्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरीदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजां नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्कन्दकण्ठश्च मे कण्ठा भुजौ पातु महाभुजा स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वस्थितस्तथा नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पदौ मन्दगतिः पातु शर्वाङ्ग पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजा। व्ययजन्म द्वितीयस्थो नृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेयन्निर्मितं पुरा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। नीलाम्बरो नीलिवपुः किरीटी गृध्रस्थितत्रासकरो धनुष्मान् चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। षड्स्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरीदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो यमानुजां नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्कन्दकण्ठश्च मे कण्ठा भुजौ पातु महाभुजा स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वस्थितस्तथा नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पदौ मन्दगतिः पातु शर्वाङ्ग पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजा। व्ययजन्म द्वितीयस्थो नृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्येयन्निर्मितं पुरा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। नीलाम्बरो नीलिवपुः किरीटी गृध्रस्थितत्रासकरो धनुष्मान्। चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। षोडशं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौर्येरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णो यमानुजां। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्कन्दकण्ठश्च मे कण्ठा भुजौ पातु महाभुजा। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्यतस्तथा। नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो जानुयुगं तथा। पदौ मन्दगतिः पातु शर्वाङ्ग पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजा। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्येयन्निर्मितं पुरा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। नीलाम्बरो नीलिवपुः किरीटी गृध्रस्थितत्रासकरो धनुष्मान्। चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। षोडशं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौर्येरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णो यमानुजां। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्कन्दकण्ठश्च मे कण्ठा भुजौ पातु महाभुजा। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्यतस्तथा। नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो जानुयुगं तथा। पदौ मन्दगतिः पातु शर्वाङ्ग पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजा। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्येयन्निर्मितं पुरा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। नीलाम्बरो नीलिवपुः किरीटी गृध्रस्थितत्रासकरो धनुष्मान्। चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। षोडशं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौर्येरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णो यमानुजां। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्कन्दकण्ठश्च मे कण्ठा भुजौ पातु महाभुजा। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्यतस्तथा। नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो जानुयुगं तथा। पदौ मन्दगतिः पातु शर्वाङ्ग पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजा। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्येयन्निर्मितं पुरा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। नीलाम्बरो नीलिवपुः किरीटी गृध्रस्थितत्रासकरो धनुष्मान्। चतुर्भुज सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। षोडशं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौर्येरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णो यमानुजां। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्कन्दकण्ठश्च मे कण्ठा भुजौ पातु महाभुजा। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्यतस्तथा। नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो जानुयुगं तथा। पदौ मन्दगतिः पातु शर्वाङ्ग पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजा। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्येयन्निर्मितं पुरा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। नीलाम्बरो नीलिवपुः किरीटी गृध्रस्थितत्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। षडश्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौर्येरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णो यमानुजां। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्कन्दकण्ठश्च मे कण्ठा भुजौ पातु महाभुजा। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्ततस्तथा। नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पदौ मन्दगतिः पातु शर्वाङ्ग पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजा। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्येयन्निर्मितं पुरा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। नीलाम्बरो नीलिवपुः किरीटी गृध्रस्थितत्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। षडश्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौर्येरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णो यमानुजां। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्कन्दकण्ठश्च मे कण्ठा भुजौ पातु महाभुजा। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्ततस्तथा। नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पदौ मन्दगतिः पातु शर्वाङ्ग पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवन्तु सूर्यजा। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्येयन्निर्मितं पुरा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः।